मन्यः। नमो नमः। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसुवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मणित्रयम् रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 32 पाठः गतपाठः प्रवृत्तः। तस्मिन् 32 पाठे अस्माभिः तत्र सूत्रं पठितुम् आरब्धम्। दिवा विभानिशा प्रभा भास्कारान्तानन्तादिबहुनान्ति किं दीपिलिबिबलिभक्तिकर्तृक्षेत्रसङ्ख्या जङ्घाबाह्वहर्य तद्धनुदर्शु इति। अस्य सूत्रस्य अर्थः च दृष्टः यत् येषु दिवा इत्यादिषु तत्र सप्तविंशतिषु उपपदेषु सत्सु कृञ धातोः टप् प्रत्ययः भवति हेत्वादौ अपि। तत्र हेतुताच्छील्यानुलोम्यानि एते अर्थाः ये पूर्वं पठिताः तेषु अपि तद्भिन्नेषु अपि अर्थेषु टप् प्रत्ययः भवति इति अर्थः दृष्टः। किञ्च कर्तृर्थे भवति इति तु अस्माभिः पठितमेव। ततः दिवाकरः दिवाकरोति इति दिवाकरः विभां करोति इति विभाकरः निशां करोति इति निशाकरः। इमानि उदाहरणानि क्रमशः साधितानि। भाः करोति इति भासं करोति इति भास्करः। तत्र कस्कादिषु च अनेन विसर्गस्य सकारादेशः। बहुं करोति इति बहुकरः इत्यत्र अपि बहु इति उपपदे कृ धातोः तत्र टप् प्रत्ययं कृत्वा बहुकरः इति उदाहरणं साधितम्। सिद्धान्तः कश्चन अत्र श्रुतः यत् बहुशब्दस्य वैपुल्यार्थं संख्यापेक्षया पृथक् ग्रहणम् इति। नाम सूत्रे संख्याग्रहणं कृतं खलु, अतः बहुगणवतुडति संख्या इत्युक्तत्वात् संख्या द्वारा एव बहु इत्येतस्यापि ग्रहणं भवति खलु। तर्हि बहु एतस्य पृथक्तया ग्रहणं किमर्थं कर्तव्यम् इति चेत् तत्र उक्तं संख्याग्रहणेनैव बहुग्रहणमपि बहुग्रहणे अपि सिद्धे पुनरपि बहुग्रहणं बहुशब्दस्य वैपुल्यार्थं कृतं वर्तते। नाम अत्र बहुशब्दः संख्यावाचकः नास्ति, वैपुल्यार्थवाचकः अस्ति। वैपुल्यं नाम अधिकम्, आधिक्यम्। अतः
संख्यावाचकः तु यः बहुशब्दः सः अत्र न गृहीष्यते। वैपुल्यवाचकः एव बहुशब्दः अत्र गृहीष्यते इति सविस्तरम् अस्माभिः गते पाठे विचारितम्। ततः हा, एतावान् विषयः गते पाठे अस्माभिः पठितः। मन्ये विषयः एषः भवद्भिः विचारितः स्यात्, स्पष्टता च स्यात्। यदि नास्ति तर्हि भवन्तः प्रश्नं प्रष्टुम् अर्हन्ति, अन्यथा वयम् अग्रिमविचारं प्रति गच्छामः। क्षणमेकम्। हा, अस्तु। हा, अग्रे किं कथयति तदधुना वयं पश्यामः। अग्रे कथयति लिपि लिबि शब्दौ एकक्षणम्। लिपि लिबि शब्दौ पर्यायौ इति अस्माभिः एतावता सूत्रं पश्यन्ति भवन्तः यदि तर्हि किं किं पठितं। दिवा विभा निशा प्रभा भास, कार अनंत आदि बहु, एवं खलु। बहु शब्दोत्तरं वस्तुतः नान्दी किम्, एतत् शब्दद्वयम् इतोपि अस्ति खलु। अतः लिपि शब्दस्य तु चर्चा पश्चात् भविष्यति। तर्हि आदौ नान्दी शब्दविषये चिन्तय पश्यतु। बहु बहु यावत् चर्चा कृता आसीत् खलु गते पाठे। इदानीं नान्दी शब्दमादाय कुर्मः। तर्हि किम् उदाहरणं। कौमुद्यां सर्वाणि उदाहरणानि न दत्तानि सन्ति, परन्तु येषु येषु उदाहरणेषु कश्चन विशेषः अस्ति तान्येव उदाहरणानि दत्तानि सन्ति। अन्यानि उदाहरणानि तु तत्र अध्येतारः स्वतः एव साधयितुं शक्नुवन्ति इति कृत्वा तत्र न दत्तानि सन्ति अन्यानि उदाहरणानि। अस्तु, तर्हि तत्र अ, नान्दी, हा, नान्दी इति शब्दः यः अस्ति खलु। नान्दी शब्दः यः अस्ति प्रयोगः तु अत्र कः सेत्स्यति, नान्दीकरः इति। तर्हि नान्दी इति किं भवति तद्विषये किञ्चित् ज्ञातव्यं भवति। नान्दी इति शब्दः स्त्रीलिङ्गे भवति, ईकारान्तः भवति। तत्र कस्मिंश्चित् अनुष्ठानविशेषे कस्मिंश्चित् मङ्गलकार्यस्य आरम्भे देवतानाम् अथवा द्विजानाम् अथवा ब्राह्मणानां कश्चन आशीर्वादः भवति अथवा आशीर्वचनविशेषः भवति। बहवः तत्र अनुष्ठानादिषु एवं कारयन्ति अपि, भवद्भिः श्रुतमपि स्यात्। यथा गृहे वैदिकम् अनुष्ठानं किमपि अस्ति, शतचण्डी अनुष्ठानम् इति यदि अस्ति तर्हि आम्, नाटके आरम्भे भविष्यति, सत्यं तदपि अस्ति। सन्देशे भवती वदन्ती अस्ति विजया महोदय। नाटकस्य आरम्भे अपि भवति, परन्तु केवलं नाटकस्य आरम्भे एव न, तत्र बहुषु अनुष्ठानेषु अनुष्ठाने यः कोऽपि विघ्नः न जायेत, अथवा विघ्नश्जातश्चेदपि विघ्नः जातश्चेदपि तर्हि तेन विघ्नेन तद् अनुष्ठानं बाधितं न स्यात्। अत्र उत्तरभारते पौराणिके सम्प्रदाये बृहदनुष्ठानं किमपि अस्ति यदि, यथा भागवतकथायाः आयोजनं, नवरात्रकाले चण्डीपाठस्य आयोजनं,
अथवा चतुर्वेदयज्ञपारायणस्य आयोजनं तेषाम् आरम्भे नान्दी श्राद्धं कुर्वन्ति अथवा नान्दी विधानं कुर्वन्ति। तेन किं भवति, यथा उदाहरणाय कस्यचित् गृहे नवरात्रसमये चण्डीपाठः आरब्धः, तर्हि तृतीय अथवा चतुर्थे दिवसे अथवा पाठस्य मध्ये एव नवरात्रकाले गृहे कोऽपि दिवङ्गतः अथवा कोऽपि जन्म प्राप्तवान्, तर्हि अ, या शुद्धिः तस्य अनुष्ठानस्य कृते अपेक्षिता भवति सा शुद्धिः भङ्गा भवति। तर्हि सः शुद्धिभङ्गः न जायेत, तदर्थं नान्दीवचनम् आदौ कुर्वन्ति इति अस्ति। अपि च तत्र कल्पद्रुमे उक्तं नाटकाद् नाटकाद्यादौ नाटकादौ नाटकादि आदौ, तत्र आदिशब्देन अन्यानि अनुष्ठानानि अपि ग्राह्याणि, केवलं नाटकमेव न, परन्तु नाटकात् अन्यानि अपि भिन्नानि कर्माणि अनुष्ठानादीनि अत्र ग्राह्याणि, येषाम् आरम्भे कश्चन मङ्गल मङ्गलाशीर्वादविशेषः द्विजानां पक्षात् क्रियते। ततः दोषः न भवति। मध्ये यदि सूतकपातकादि प्रवृत्तिः अपि जायते, नाम कस्यचन जननम् अथवा मरणमपि जायते, तदा तस्य सः कालः दोषयुक्तः, तदनुष्ठानं दोषयुक्तं न भवति। एतादृशे अर्थे एतादृशम् अर्थं वहति एषः नान्दी इति शब्दः। तर्हि नान्दीं करोति इति नान्दीकरः। नान्दी इति उपपदे सति, कर्मण्युपपदे सति कृधातोः पूर्वदेव टप् प्रत्ययः भवति। धातोः गुणः तस्य उरण्डपरः इत्यनेन रपरत्वादिकं कृत्वा नान्दीकरः इति उदाहरणं सिद्धं भवति। अग्रिमः शब्दः अस्ति किम् इति सूत्रे। तर्हि किं करोति इति किङ्करः, एवमत्र उदाहरणं सेत्स्यति। किम् इति शब्दस्य बहवः अर्थाः भवन्ति, भवन्तः जानन्ति। किं शब्दः प्रश्नवाचकः अपि अस्ति, किं शब्दः कुत्सितार्थवाचकः निन्दावाचकः अपि अस्ति, किं शब्दः अव्ययमपि अस्ति प्रश्नार्थकः। अतः किं करोति इति विग्रहे किम् इति उपपदे कृधातोः टप् प्रत्ययः भवति। समीचीनम्। किम् इत्यत्र मकारस्य अनुस्वारः भवति, तस्य अनुस्वारस्य यैपरसवर्णः इत्यनेन ङ इति आदेशः भवति। किङ्करः, किङ्करः इति उदाहरणं सिद्धं भवति। नाम तत्र एवं परसवर्णत्वेन एवमागच्छति खलु, किङ् एवं प्रसङ्गकारः, पुनः क अत्र लिखामि किङ्करः, एवं एतदत्र रूपं सिद्धं भवति। इदानीमग्रे, नाम एतयोः तु द्वयोः शब्दयोः कोऽपि तथा विशेषः नास्ति, अध्येतारः स्वयमेव साधयिष्यन्ति। अतः अग्रे इदानीं लिपि लिबि इति एतौ द्वौ शब्दौ पुरस्कृत्य कथयति। किं कथयति? लिपि लिबि शब्दौ पर्यायौ इति। अर्थात् सूत्रे पठितः लिपि इति शब्दः, पठितः च लिबि इति शब्दः, एतद्द्वयं पर्यायवाचकम् अस्ति। लिपिशब्देन वयं कमर्थं गृह्णीमः? लिपिशब्देन वयं यथा देवनागरी इति लिपिः अस्ति, गुरुमुखी इति लिपिः अस्ति, दक्षिणभारते कन्नड तमिळ तेलुगु इत्यादि लिपयः सन्ति। संस्कृतस्य आद्या प्राचीना च ब्राह्मी लिपिः अस्ति, ग्रन्थलिपिः अस्ति, तद्वत्। अतः एतौ उभौ अपि पर्यायशब्दौ स्तः। पकार बकारयोः भेदः अस्ति। लिपि इत्यत्र पकारः अस्ति, लिबि इत्यत्र बकारः अस्ति। तर्हि अत्र
किं रूपं रूपं तु सरलम् अस्ति। लिपिं करोति इति लिपिकरः इति रूपं भविष्यति। लिपि उपपदे कृधातोः टप् प्रत्ययः। लिबिं करोति इति लिबिकरः। लिबि उपपदे सति कृधातोः अत्रापि टप् प्रत्ययः भवति। लिबिकरः इति उदाहरणं सिद्धं भवति। समीचीनं। स्क्रिप्ट् इति यद् वदामः वयम् आङ्ग्लभाषया सः अर्थः। अग्रे सूत्रे बलि एतेन तु साक्षात् सङ्ख्याचर्चा आरब्धा अस्ति इतः, परन्तु ततः पूर्वं ये अन्येपि शब्दाः सन्ति वयं तेषां शब्दानां विषये अपि किञ्चित् चर्चां कुर्मः। उदाहरणम् एकवारम् उक्त्वा अग्रे गच्छामः। आम्, तर्हि बलिं करोति इति बलिकरः, भक्तिं करोति इति भक्तिकरः, कर्तारं करोति इति कर्तृकरः। समीचीनं। कर्तृशब्दस्य द्वितीया एकवचनं भवति खलु कर्तारम्, अथ कर्तृकरः। कर्तुः अपि निर्माणं यः करोति सः कर्तृकरः। पुनः चित्रं करोति इति चित्रकरः। समीचीनं। क्षेत्रं करोति इति क्षेत्रकरः। हा, इदानीं सङ्ख्यायाः क्रमः अस्ति अत्र। सङ्ख्याविषये कथयति मूले पश्यन्तु। सङ्ख्या एक करः न उदाहरणं वदति एककरः द्विकरः इति। नाम एकं करोति इति एककरः, द्वौ करोति इति द्विकरः, त्रीन् करोति इति त्रिकरः, चतुरः करोति इति चतुष्करः। एवम् अत्र अनन्तानि उदाहरणानि, नाम यावत्यः सङ्ख्याः सन्ति तावन्ति उदाहरणानि अत्र भवितुमर्हन्ति। शतं करोति इति शतकरः। एवं सम्यक्। ततः संख्या एतदनन्तरं अ, कः शब्दः अस्ति मूले जङ्घा इति अस्ति। जङ्घां करोति इति जङ्घाकरः। तर्हि जङ्घायाः करणं नाम का अत्र विवक्षा। जङ्घा नाम जघनस्थलं शरीराङ्गविशेषः। कटिभागात् जानुभागं यावत् पादे यः मांसमयभागविशेषः भवति सः जङ्घा इति उच्यते स्त्रीलिङ्गे। तर्हि जङ्घां करोति नाम को अभिप्रायः। नाम तत्र कश्चन धावकः युवकः अथवा यः कोऽपि मनुष्यः व्यायामादिना स्वकीयां जङ्घां प्रबलां पुष्टां अथवा किमपि अन्यविधरीत्या स्नानेन तैललेपनादिना वा स्वस्थाम् अथवा सुदृढां करोति इति अभिप्रायः। जङ्घाकरः कदाचित् वाङ्मयप्रयोगाः भवितुम् अर्हन्ति। यथा दुर्योधनः सिद्धः जातः युद्धार्थं, तर्हि सः मम शरीरस्य अङ्गानि पुष्टानि भवेयुः, दृढानि भवेयुः, अतः मम जङ्घाम् इतोपि स्ट्राङ्ग् करोमि। अद्यतनजनाः जिम् मध्ये गत्वा तत्र विविधान् व्यायामान् कृत्वा जङ्घां सुदृढां कुर्वन्ति, शरीरं च सुदृढं कुर्वन्ति। अतः तादृशानां कृते जङ्घाकरः, जङ्घाकराः एते इति प्रयोगः सम्भवति। समीचीनम्। ततः अग्रे अत्र शब्दः वर्तते बाहुशब्दः। किं खलु जङ्घा बाहु। तर्हि बाहु एतस्यापि उदाहरणं न दृश्यते खलु, न दृश्यते। तर्हि बाहुं करोति इति बाहुकरः। अत्रापि तथैव समन्वयितम्। यथा कश्चन मल्लः सम्यक्तया व्यायामं करोति, डिप्स् इति यद् वदामः, अथवा तदेव उत्तमान् पदार्थान् संलेप्य सम्यक् बाहोः संरक्षणं करोति, तादृशः सः बाहुकरः। अथवा कश्चन कृत्रिमां
कृत्रिमं बाहुं निर्माति। यथा भवन्ति खलु, वयं माल् प्रति गच्छामः, तत्र कश्चन एकः नाम स्टेच्यूवत् एव भवति, तस्य अन्तः पिण्डविशेषः प्लास्टिक् द्वारा निर्मितः भवति, तस्य उपरि वस्त्राणि धारितानि भवन्ति। सः पुरुषवत् दृश्यते अथवा सा महिलावत् दृश्यते। तर्हि कश्चन किमपि यन्त्रम् अथवा कश्चन जनः तादृशस्य निर्माणं यदा करोति, तदा तस्य विविधानाम् अङ्गानां यदा निर्माणं कुर्वन् भवति, तदा बाहोः अपि निर्माणं करोति, तदा बाहुकरः। तादृशे सन्दर्भे अपि एषः प्रयोगः वक्तुं शक्यते। जङ्घाकरः इति तादृशे सन्दर्भे अपि वक्तुं शक्यते, यदि कृत्रिमा जङ्घः कृत्रिमः बाहुः निर्मीयमाणः अस्ति तर्हि। वाङ्मयप्रयोगानुसारमेव एषा सर्वापि व्यवस्था अस्ति। समीचीनम्। अग्रे अग्रिमः शब्दः अस्ति अहर्। बाहु धनम् अहर्। हम्म, नाम अत्र वस्तुतः मूलतः शब्दः तु भवति अहन् शब्दः। अहन् शब्दः कस्मिन् अर्थे भवति भवन्तः जानीयुः? दिनार्थे भवति। दिनम् इति अर्थे अहन् शब्दः प्रयुज्यते। तर्हि अहः करोति इति अत्र उदाहरणं भविष्यति अहस्करः। अहः करोति इति अहस्करः। तर्हि प्रकृते उक्तवान् अस्ति, पश्यन्तु, विशेषः कः अस्ति, तं विशेषम् उक्तवान् अस्ति, कस्कादित्वात् अहस्करः। हम्म? तत्र किं भवति? अहः करोति इति विग्रहः भवति। अहन् अम् कृ दिवाविभा टप् प्रत्ययः भवति। अहन् अम् कृ अ। ततः धातोः गुणः भवति अहन् कर अ। अहन् कर। ततः एकं सूत्रं सन्धिप्रकरणे पठ्यते रोसुपि। रोसुपि इत्यनेन सूत्रेण नकारस्य रेफादेशः भवति। अहर् कर। तदनन्तरं रेफस्य विसर्गः भवति अहः कर। तदनन्तरं कस्कादिषु च इत्यनेन सूत्रेण विसर्गस्य स्थाने सकारः भवति, अतः अहस्करः। तर्हि दिनं करोति यः सः कः भवति? सूर्यः इत्यपि वक्तुं शक्यते। तस्य आगमनेन दिनस्य निर्माणं भवति। अथवा ईश्वरः अपि भवितुमर्हति, यः अस्याः सर्वस्यापि सृष्टेः रचयिता अस्ति। समीचीनम्। इदानीम् अग्रे केचन शब्दाः सन्ति, तान् शब्दान् न पठितवान् अस्ति, अग्रिममेव विशेषं वदन् अस्ति, परन्तु वयं तान् शब्दान् स्वीकृत्यापि विचारं करिष्यामः। अग्रे तर्हि अहर् एतदनन्तरं वस्तुतः अत्र तदेव सन्धिकारणात् नकारस्य रेफः जातः अस्ति अहन् शब्दस्य। अत्र एवं शङ्कां न कुर्वन्तु यत् अत्र तु अहर् इति दृश्यते खलु, भवान् तु कथयति अहन् इति शब्दः अस्ति। न, तत्र समासे अपि नाम सूत्रस्य अस्मिन् पदे अपि नकारस्य स्थाने रेफादेशः भवति रोसुपि इत्यनेन। अस्तु। हा, तर्हि ततः अग्रिमः शब्दः अस्ति अत्र यत्। कः शब्दः अस्ति? यत्। तर्हि प्रकृते यत् करोति। अहं चिन्तयामि एतेन तु यत् विषय उदाहरणानि न दत्तानि, अग्रे अपि दत्तानि सन्ति खलु। यत् करा तत् करा, न न वार्तिकमस्ति। एकक्षणम् एकक्षणं किम् अस्ति? किं यत्तद् बहुषु क्रियोज् विधानम्। अच्छा, एकक्षणम् एकक्षणम्। किं यत्तद् बहुकरः इति रूपं पूर्वं साधितं खलु अस्माभिः, कुत्र? पृथग्ग्रहणार्थं, हा, बहुशब्दः वैपुल्यार्थं सङ्ख्यापेक्षया पृथग्ग्रहणम्। अस्तु, उदाहरणं तु न दत्तम्। तर्हि अत्र वार्तिकम् अस्ति एकं। किं किं यत्तद् बहुषु, नाम एषः यः किं शब्दः पठितः, अपि च यत् शब्दः यः अस्ति, तत् च शब्दः यः अस्ति, अपि च बहुशब्दः। अत्र पश्यन्तु,
एषः। एते चत्वारः ये शब्दाः सन्ति, एतेषु उपपदेषु कृ धातोः ट न भवति, अच् प्रत्ययः भवति इति सूत्रकारस्य परिगणने किञ्चित् प्रत्ययविधाने परिष्कारं कृतवान् अस्ति वार्तिककारः। सम्यक्। तर्हि अतएव प्रकृते अ, नाम साक्षात् अधुना उदाहरणं न दत्तं वस्तुतः। भट्टोजीदीक्षितेन तस्य भट्टोजीदीक्षितस्य अपेक्षितम् आसीत् यत् क्रमशः वदेत्। अहस्करः एतदनन्तरम् एतद् वार्तिकम् अत्र मध्ये कथयेत्। तथापि चिन्ता मास्तु, भवन्तः विषयं ध्यानेन शृण्वन्तः सन्ति तर्हि सर्वस्यापि अत्र विषयस्य अवगमनं भविष्यति। तर्हि अहम् अधुना किं कुर्वन् अस्मि, क्रमशः एव गच्छन् अस्मि। यत् शब्दविषये तत् शब्दविषये एव चर्चां करिष्यामि। ततः पूर्वम् इदानीं किं शब्दस्यापि पुनः चर्चा करणीया भविष्यति, बहुशब्दस्यापि पुनः चर्चा करणीया भविष्यति। वदामि, पूर्वम् अस्माभिः बहुशब्दात् कृधातोः, बहु उपपदे कृधातोः टप् प्रत्ययः कृतः खलु, तथा नास्ति। किं शब्दात् किम् उपपदे सति कृधातोः अपि टप् प्रत्ययः कृतः खलु, तथापि नास्ति। अत्र कश्चन विशेषः अस्ति, सः विशेषः अवधानेन श्रोतव्यः। वार्तिकम् अस्ति। वार्तिकं कथयति यत् सूत्रे किं शब्दः पठितः अस्ति, यत् शब्दः पठितः अस्ति, तद् शब्दः पठितः अस्ति, बहु इति च यः शब्दः पठितः अस्ति, एतेषु शब्देषु उपपदेषु सत्सु कृधातोः ट प्रत्ययः यः सूत्रेण विहितः सः न भवति। एतेभ्यः कृधातोः अज् विधानम्, अर्थात् अज् इति एव अत्र प्रत्ययः भवति इत्यर्थः। अच् प्रत्ययः एव भवति। तर्हि वयं ये अध्येतारः स्मः, अस्माकं पुरतः प्रश्नः उत्तिष्ठति मनसि। कः प्रश्नः? यत् सूत्रकारेण, नाम एतेभ्यः चतुर्भ्यः शब्देभ्यः सूत्रकारेण एतेषु चतुर्षु शब्देषु उपपदेषु सत्सु कृधातोः सूत्रकारेण तु उक्तः टप् प्रत्ययः। वार्तिककारः तु भिन्नं कथयति। सः तु कथयति अत्र टप् प्रत्ययः न भवति, अत्र तु कः प्रत्ययः भवति? अच् प्रत्ययः भवति। तर्हि अस्माभिः इदानीं कस्य वचनम् अङ्गीकरणीयम्? अस्माभिः अधुना सूत्रकारस्य वचनम् अङ्गीकरणीयम् अथवा वार्तिककारस्य वचनम् अङ्गीकरणीयम्? सूत्रकारः तु कथयति टप् प्रत्ययः भवति, परन्तु वार्तिककारः कथयति नैव, एतेषु उपपदेषु सत्सु तत्र कृधातोः अच् प्रत्ययः एव भवति इति कथयति। तर्हि अस्माभिः किम् अङ्गीकरणीयम् इति चेत् अत्र कश्चन सिद्धान्तः अस्ति। सः सिद्धान्तः पूर्वं चर्चितः अस्ति, कदाचित् भवद्भिः श्रुतः स्यात्। कः सिद्धान्तः? यथोत्तरं मुनीनां प्रामाण्यम्। सम्यक्। अस्य कः अर्थः अस्ति? नाम व्याकरणशास्त्रे यदा सिद्धान्तनिर्णयः करणीयः भवति तदा उत्तरोत्तरं विद्यमानस्य मुनेः एव वचनस्य प्रामाण्यं भवति। यथा सूत्रे प्रकृते तु एतेषु चतुर्षु शब्देषु उपपदेषु सत्सु, अर्थात इन चारों उपपदों के रहते हुए कृ धातोः टप् प्रत्ययः उक्तः अस्ति, परन्तु वार्तिककारः तु अच् प्रत्ययं कथयति। तर्हि एतादृश भेदे उत्पन्ने वैयाकरणैः एकः सिद्धान्तः तत्र आश्रीयते। कः सिद्धान्तः? यथोत्तरं मुनीनां प्रामाण्यम्। अर्थात् प्राक्तन मुनेः अपेक्षया उत्तरवर्ती यः मुनिः तस्य वचनस्य प्रामाण्यं भवति। प्राक्तनयोः द्वयोः मुन्योः वचनस्य अपेक्षया तृतीयस्य
मुनेः वचनस्य प्रामाण्यं भवति। हम्म? भेदः तत् भेदः सर्वत्र नास्ति। वार्तिकानि तु सूत्राणाम् अर्थस्य बोधार्थमेव प्रवृत्तानि। किमस्ति वार्तिकलक्षणम्? उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहुः वार्तिकज्ञाः विचक्षणाः इति खलु। तर्हि तत्र वार्तिके कश्चन विषयः उक्तः अस्ति, क्षन्तव्य, सूत्रे यः विषयः उक्तः अस्ति तस्य चर्चा वार्तिके भवति। सूत्रे कश्चन विषयः अनुक्तः अस्ति, तस्यापि चर्चा वार्तिके भवति। सूत्रे कश्चन विषयः यदि दुरुक्तः भवति, नाम क्लेशेन क्लिष्टः अस्ति, नावगम्यमानमस्ति, तस्यापि चर्चा स्पष्टतार्थं वार्तिके भवति। कदाचित् वार्तिकेनापि सिद्धान्तनिर्णयः न जायते, तदा भाष्यकारः पतञ्जलिः अस्माकं कृते बोधयति। वार्तिकस्य मतं स्वीकरणीयम् अथवा तत्र सूत्रकारस्य मतं स्वीकरणीयम् इति भाष्यकारः अस्मान् बोधयति। भाष्ये च एतद् वार्तिकं स्वीकृतम् अस्ति, अस्य वार्तिकस्य खण्डनं न कृतम् अस्ति। अत एव भट्टोजीदीक्षितमहोदयः एतद् वार्तिकम् अत्र कौमुद्यां पठितवान्। यतः मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इति अस्ति खलु। वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति अस्ति खलु। तर्हि भट्टोजीदीक्षितः त्रयाणामपि मुनीनां विषये सर्वम् अत्र अस्मिन् स्थले दृष्टवान्। तर्हि सः निर्णयं कृतवान्, आम्, अत्र तु नाम किं यत्तद् बहुषु क्रियः टप् प्रत्ययः यद्यपि सूत्रकारेण उक्तः, परन्तु वार्तिककारेण सः तत्र न स्वीकृतः, अच् प्रत्ययः एव कृतः अस्ति। भाष्यकारेण च अत्र खण्डनं न कृतम् अस्ति, भाष्यकारेणापि एतद् वार्तिकं स्वीकृतम् अस्ति, अतः कौमुद्याम् अहमपि एतद् वार्तिकं पठामि। कौमुद्यां किं सर्वाणि वार्तिकानि सन्ति वा? न सन्ति। भाष्ये तत्र पूर्वपक्ष उपस्थापनपरकं यद् वार्तिकं भवति, पुनः तस्य उत्तरपक्षस्थापनं यद् वार्तिकं भवति, कस्यचित् सिद्धान्तस्य निर्णयाय भाष्ये कदाचित् एकत्रैव 100 वार्तिकानि लप्स्यन्ते। तानि सर्वाणि अत्र न स्वीकृतानि सन्ति। अन्ततः येन वार्तिकेन सिद्धान्तसिद्धिः जायते, तादृशानि मुख्यानि वार्तिकानि एव कौमुद्यां निवेशितानि सन्ति। सम्यक्। तर्हि अत्र यथोत्तरं मुनीनां प्रामाण्यम् इति वचनं पुरस्कृत्य एतद् वचनं कुतः आगतम् इति चेत्, महाभाष्यस्य व्याख्याता श्रीमान् कैयटमहोदयः येन प्रदीपः इत्याख्या व्याख्या लिखिता, सः धिन्वी कृण्व्यो रच इति सूत्रे भाष्ये यथोत्तरं मुनीनां प्रामाण्यम् इति तत्र कथयति। समीचीनम्। अतः तत्र सः सिद्धान्तः च सर्वैः वैयाकरणैः स्वीक्रियते। अतः अत्र अस्माभिः एतेषु तत्र अच् प्रत्ययः एव क्रियते। इदानीं तत्र जिज्ञासा एषा जायते यत् किम् उपपदे किङ्करः शब्दः, यत् उपपदे यत्करः शब्दः, तद् उपपदे तत्करः शब्दः, बहु उपपदे बहुकरः शब्दः। एते शब्दाः तु टप्रत्ययेनापि खलु सिद्ध्यन्ति। किमर्थम् एतेषु उपपदेषु सत्सु क्रियः अच् प्रत्ययस्य एव विधानं करणीयम्? तत्र कश्चन विशेषः अस्ति, पश्यन्तु। इति वार्तिकं, वार्तिकस्य अर्थः अस्माभिः ज्ञातः। उदाहरणानि पश्यन्तु, उदाहरणानि दृष्ट्वा अत्र ज्ञायते। पश्यन्तु, किङ्करा, यत्करा, तत्करा। स्त्री यदि टप् प्रत्ययः स्यात् खलु, किङ्करशब्दः टप् प्रत्ययान्तः यदि साध्येत, तर्हि स्त्रीलिङ्गे टिड्ढाणय द्वयसजदग्नैमात्र च तयप् ठक्टिङ् कोर्पः इत्यनेन सूत्रेण तत्र नीप् प्रत्ययस्य प्रसक्त्या किङ्करी इति उदाहरणं स्यात्। तत् नापेक्षितम्। उदाहरणं टाबन्तमेव अपेक्षितम्। अजाद्यतष्टापितेन टाबेव स्यात्।
स च टाप् तदा एव भविष्यति यदि ङीप् न भविष्यति। यथा टापः अपवादः ङीप्, एवं खलु। अतः ङीपः प्रसक्तिः न भवतु यत् वाङ्मये। अत्र आकारान्तः शब्दाः दृश्यन्ते, ते च आकारान्तः च एते शब्दाः तत्र अ, नाम अ, तिदन्ताः यदा न भविष्यन्ति तदा एव सेत्स्यन्ति। नाम टाप् प्रत्ययः तदा एव भविष्यति यदि एते, अत्र टित् प्रत्ययः नास्ति। टित् प्रत्ययः कः अस्ति? ट अस्ति। अतः अत्र अच् प्रत्ययस्य एव विधानं क्रियते। अतः किङ्कर आ किङ्करा, यत्कर आ यत्करा, तत्कर आ तत्कर। यत्कर तत्कर इत्यत्र कः? यत्कर इत्यत्र उपपदे मूलशब्दः कः अस्ति? यद् इति दकारान्तः सर्वनामशब्दः अस्ति। तत्कर इत्यत्र उपपदे मूलशब्दः कः अस्ति? तद् इति दकारान्तः अस्ति। समीचीनम्। अतः अत्र किं भवति? खरिच इत्यनेन, यदा समासप्रक्रिया सर्वापि क्रियते, खरिच इत्यनेन अनयोः द्वयोः दकारयोः स्थाने तकारः भवति। सम्यक्। अतः यत्करा तत्करा इति रूपं सिद्धं भवति। अन्यथा किङ्करी यत्करी तत्करी इत्यादीनि उदाहरणानि भवन्ति स्म, तानि तु अत्र नापेक्षितानि इति। सम्यक्। तदेव कथय हेत्वादौ, नाम क्रियो हेतुताच्छील्यानुलोम्येषु इति अर्थानामपि अनुवृत्तिः अस्ति खलु। कुत्र? दिवाविवह इत्यत्र कथयति हेत्वादौ टं बाधित्वा परत्वात् अच्। नाम हेत्वा, ते च अर्थाः अस्माभिः गतेषु पाठेषु विस्तरेण चर्चिताः, तत्र मया पुनः वक्तव्यमिति नास्ति। हेत्वादिषु अर्थेषु टप् प्रत्ययस्य बाधं कृत्वा अत्र अच् प्रत्ययः भवति इति। क्रियो हेत्वा, क्रियो हेतुदाच्छील्यानुलोमेषु तेनापि टप् प्रत्ययः खलु क्रियते। परन्तु दिवाविभा इत्यत्र पाठसामर्थ्यादपि टप् प्रत्ययः अत्र प्राप्यमाणः आसीत्। अतः द्वयोः अपि अत्र परत्वात्, नाम एतेन वार्तिकेन बाधः क्रियते, अतः अच् एव भवति इति। सम्यक्। अत्र एकः विशेषः इतोपि अस्ति। एतावान् विषयः यदि अवगतः तदा एव अग्रिमः विषयः अपि स्पष्टः भवति। मन्ये अवगतः स्यात्। यदि प्रश्नः अस्ति तर्हि भवन्तः कदापि पृच्छन्तु, क्लेशः नास्ति। कथं तर्हि किङ्करी इत्यादयः प्रयोगाः श्रूयन्ते वाङ्मये? भवता तु अत्यन्तं विस्तृतं सिद्धान्तं बोधयित्वा उक्तं यत् टप्रत्ययः न वार्तिकेन तत्र अच् एव भवति, यथोत्तरं मुनीनां प्रामाण्यम् इत्यादिकम् इत्यादिकं बहु बहु उक्तं। परन्तु किङ्करीति शब्दः श्रूयते खलु वाङ्मये, तस्य सिद्धिः कथम् इति चेत् तत्र उच्यते पुंयोगे ङीष् इति। नाम यदि पुंयोगः अस्ति तदर्थं स्त्रीप्रत्ययप्रकरणे पुंयोगादाख्यायाम् इति सूत्रस्य बोधः भवतां स्यात्। पुंयोग पुंयोग प्रसंगे सति कस्माच्चित् शब्दात् नीष् प्रत्ययः भवति। यथा गोपस्य स्त्री गोपी, तस्याः पुंसा योगः अस्ति। अर्थात् कस्यचित् पुरुषस्य काचित् पत्नी यदि विवक्षिता वर्तते, तस्य स्त्री यदि काचित् विवक्षिता वर्तते, तदा तु ङीष् एव भवति। अतः किङ्करस्य यदि काचित् पत्नी अस्ति, तस्य काचित् यदि स्त्री महिला अस्ति, तदा ङीष् भविष्यति। तस्मिन् अर्थे एव किङ्करी इति रूपं सिद्धं भवति। यदि तु पुंयोगः नास्ति, नाम सा कस्यचित् किङ्करस्य पत्नी नास्ति, परन्तु सा स्वातन्त्र्येण एव किङ्करत्वं भजते, यत्करत्वं भजते, तत्करत्वं भजते, केनचन पुरुषेण तस्याः योगः नास्ति, पुंयोगः नास्ति, तदा टाप् एव अपेक्षितः। अतः टाबन्तं ण्यन्तं च शब्दं पुरस्कृत्यापि तत्र वयं स्फुटतया अर्थभेदं द्रष्टुं शक्नुमः। हम्म? एतत् सर्वं स्त्रीप्रत्ययप्रकरणे पुंयोगादाख्यायम् इत्यत्र विस्तरेण चर्च्यते। पुनः इदानीं पृष्ठे आगच्छामः। अहं तु क्रमशः गतः, येन भवतां स्पष्टता स्यात् तदर्थम्।
इदानीम् अन्यानि उदाहरणानि यानि अवशिष्टानि सन्ति तेषां विषये अपि चर्चां कुर्मः। बहुशब्दः चर्चितः। बहुकरी इति न लिखितवान् वा एषः? एकक्षणम्। बहुकरा, किं यत्करा तत्करा बहुकरा इत्यपि लेखनीयम् अत्र न लिखितवान् अस्ति, यतः वार्तिके किम् उक्तं पश्यन्तु। किं यत्तद् बहुषु किङ्करा यत्करा तत्करा बहुकरा इत्यपि भविष्यति स्त्रीलिङ्गे। समीचीनम्। हा, तर्हि अग्रे किमस्ति? तद् जातं धनुः। धनुस् इति अत्र मूलतः शब्दः भवति। सम्यक् अत्र पश्यन्तु। तर्हि धनुः करोति इति धनुष्करः इति भविष्यति। तर्हि धनुः इति कर्मण्युपपदे कृधातोः टप् प्रत्ययः भवति। धनुः इत्यत्र मूलशब्दः धनुस् भवति। धनुष्कृत धातोः गुणः अपि च तत्र रपरत्वं धनुष्कर, ततः ससजुषोरुहितेनेन सकारस्य रुत्वं धनुरकरः, नाम रु एतस्य र अवशिष्यते धनुरकरः, खरवसाने विसर्जनीयः इत्यनेन विसर्गस्य क्षन्तव्यं रेफस्य सकारः धनुः करः इति स्थिते नित्यं समासेनुत्तरपदस्थस्य इति षत्वम् एतत् सूत्रं विसर्गसन्ध्यन्ते पठ्यते, अपूर्वं सन्धिप्रकरणे पठ्यते। सम्यक्। अतः एतेन विसर्गस्य स्थाने षकारः कृतः। अतः क्षन्तव्य अरुष्करः न धनुष्करः इति उदाहरणम् अत्र सिद्धं भवति। धनुः करोति इति धनुष्करः नाम धनुषः निर्माता यः कोऽपि। समीचीनम्। एवमेव तत्र अरुष्करः, अरुः अरुषि अरुंषि प्रायः नपुंसकलिङ्गे एव भवति एषः अपि शब्दः। अतः अरुः करोति इति अरुष्करः। एकक्षणम् अहं किञ्चित् कोशं पश्यामि। एषः शब्दः प्रायः नपुंसकलिङ्गे एव इति चिन्तयामि। अरुष् अरुः अव्ययमपि अस्ति, मर्म सन्धिस्थानं, ततः पुल्लिंगे नपुंसकलिंगे उभयथा अस्ति व्रणार्थे। व्रण जिसे हम हिंदी में बोलते हैं ना, घाव, इंजर्ड, कुछ ऐसा। सूर्यार्थे अपि अस्ति पुल्लिंगे। अस्तु, तर्हि द्वयोः लिङ्गयोः दृश्यते, बहुषु च अर्थेषु एषः शब्दः दृश्यते। सूर्यार्थः स्वीकरणीयः चेत् तर्हि अरुः अरुः अरुषं करोति इति अरुष्करः इति ईश्वरः एव भविष्यति। व्रणार्थे यदि स्वीकरणीयः चेत् तर्हि कश्चन हिंस्रः प्राणी यः व्रणं करोति अन्येषाम्, अथवा कश्चन सैनिकः योद्धा, सः अपि भवितुमर्हति। तर्हि अरुस् इति उपपदे सकारान्तः अत्र शब्दः अस्ति। कृधातोटप् प्रत्ययः पूर्ववदेव सकारस्य रुत्वं विसर्गः, तस्य विसर्गस्य च स्थाने समासे नित्यं क्षन्तव्ये समासे नित्यं समासेन उत्तरपदस्थस्य इत्यनेन सूत्रेण षत्वं भवति। अरुष्करः इति उदाहरणं च सिद्धं भवति। मन्ये सर्वेपि शब्दाः सम्पन्नाः। अरुषि इति शब्देपि विचारः कृतः। मन्ये अत्र सर्वस्यापि विचारस्य अस्माभिः स्पर्शः कृतः एव। अतः अद्यतनपाठः एतत् सूत्रं च अत्र स्थाप्यते। कश्चन प्रश्नः भवताम् अस्ति यदि, तर्हि कृपया पृच्छन्तु। नमस्कारः महोदय। नमो नमः। एकः रिक्वेस्ट् अस्ति महोदय। आमाम्। भवान् रोसुपि एतत् सूत्रं अत्र आगच्छति इति उक्तवान् खलु? आमाम्। एकवारं दर्शयति चेत् अहं सूत्रसङ्ख्या अपि लेखितुं शक्नोमि। किमपि न। एतत् अष्टाध्यायी.com भवत्याः सविधे अस्ति वा? भवती आम् परिचिता आम् अस्ति? आम् आम् महोदय। तर्हि पश्यतु। रोसुपि अत्र टङ्कणं फलकं पश्यतु। रोसुपि इति टङ्कयति चेत् अत्र पश्यतु आम् अष्टाध्यायिकाम् अत्र भवति अष्टमाध्यायस्य द्वितीयपादस्य ऊनसप्ततितमं सूत्रं भवति।
अहन् इति एतस्य रेफादेशः भवति असुपि परतः अहः अहर्ददाति अहो इत्यादीनि उदाहरणानि अत्र भवन्ति। एतत् एतत् सूत्रं तु अ, लघु अस्ति, किन्तु भवान् बृहत् सूत्रं वदति चेत् अहं उच्चारणमपि लेखितुमपि च अवगन्तुमपि च न शक्नोमि महोदय। अस्तु अतः अस्तु। एकवारं दर्शयति चेत्, यदि हा, समयः अस्ति चेदेव चिन्ता रिक्वेस्ट् नास्ति। अस्ति। यथा बृहत् सूत्रं तु अद्य एकम् आगतं, यथा अत्र नित्यं समासेनुत्तरपदस्थस्य एतत् समग्रं सूत्रम् एवमेव अस्ति कौमुद्याम्। बृहसूत्रमन्यत् चेत् पठ्यमानमेव अस्ति अस्माभिः, अतः अवश्यं वदिष्यामि। भवती तत्र अष्टाध्यायी.com मध्ये अपि तस्य सूत्रस्य किञ्चित् टङ्कणं करोति, यदि यथा एकम् अष्टाध्याय्यां लाङ्गेस्ट् सूत्रमस्ति तर्हि तस्य आरम्भात् अचतुर किञ्चित् अत्र टङ्कणं करोति, समग्रं सूत्रमेव अत्र आगच्छति। पश्यतु, अचतुर विचतुर सुचतुर स्त्री पुंसधेन नृहक् सामवाङ् मनस मनसाक्षि भ्रुवदार गवोर्वष्ठीव पदष्ठीव नक्तं दिवरात्रिं दिवाहरदिवसरजस निश्चेयस पुरुषा विषद्व्या विषत्र्या विसर्ग्यजुषजातोक्ष महोक्ष वृद्धोक्ष प्रशनगोष्ठश्वाः अष्टाध्याय्याः दीर्घतमं सूत्रम् अतः यत्किमपि सूत्रं भवति अत्र किञ्चित् टङ्कयति खलु। यथा एकम् इतोपि दीर्घं सूत्रं वदामि वा, उङ् क्षणकड् अत्र पश्य क्षणकठजिलशयनि सर्वम् अत्र उपलभ्यते। अत्र अस्माकं मित्रैः अत्र उत्तममपि कार्यं कृतमस्ति। पश्यन्तु, अत्र ध्वनिः अपि अस्ति। छण्कठजिलसेनिरढन्यय भक्तिनिन्य कक्षगोरीहण कृशाश्वर्ष्य कुमुदकाश तृण प्रेक्षाश्म सखि सङ्काश बलपक्ष कर्ण सुतङ्गम प्रगदिन्वराह कुमुदादिभ्यः। अतः सूत्राणि तु अद्य टेक्नालजि बहु अग्रे गतम् अस्ति। सूत्राणां प्राप्तिः कोऽपि तत्र कस्मैचिदपि क्लेशाय नास्ति, सौकर्येण। तथापि कुत्रचित् भ्रमः भवति, पृच्छतु, अवश्यं वदिष्यामि। अस्तु। अपि च महोदय, भवान् भानुवासरे अमरकोश कक्षायां उक्तवान्, अव्ययकोशः लिङ्क् दास्यामि, हा मां हा, स्मारयति एकवारम् इति। एकवारं स्मारयन्तु, अहं तद् प्रेषयामि, समूहे प्रेषयिष्यामि। अस्तु महोदय, अवश्यम्। बहवः धन्यवादाः। अस्तु। अन्यः कोऽपि प्रश्नः अस्ति वा मान्यः? अवगम्यते ऊर्मिलाजी? अस्तु। लक्ष्मीजी, सुब्बलक्ष्मीजी? अस्तु। आं महोदय। विजयाजी, सुधाजी? अस्तु, तर्हि वयं मङ्गलाचरणं कुर्मः। अग्रिमे पाठे पुनः मिलामः, अग्रिमबुधवासरे। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मन्त्रैः। श्रौत्रार्हन्ति जनिर्मुम्नेर्महर्षिभिरहरदिवन्तोष्टुयमानोऽप्यगुणो विभ्रुविजयतेतराम्। पूर्वार्धे कथिता स्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः सिद्धविद्यासम्प्रदायकरुभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य एषः द्वात्रिंशः पाठः खलु, न त्रयस्त्रिंशः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।